विष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यान्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ भद्रं कर्णेभिश्रुणुयामदेवाः भद्रं पश्ये बाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टु वागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ भद्रं कर्णेभिश्रुणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टु वागुंसस्तनोभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः
स्वस्तिनः पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करर्धिया वायवश्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवेर्भुवन सुवरेः पुत्रवत्त्वाय मे सुता महानाम्नीर्महामानाः महसो महसस्वः देवे पर्जन्य सुवरेः पुत्रवत्त्वाय मे सुता अपाश्नुष्णिमपारक्षः अपाश्नुष्णिमपारघम् अपाघ्रामपचावर्तिम् अपदेवेरितोहिता वज्रम् देवेरजेताविश्च भुवनम् देवसुवरेः आदित्यानदितिम् देवीम् योनिनोर्ध्वमुदीशत शिवानश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती मा देव्योमसन्दृशे स्मृतिप्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलम् सर्वैरेव विधास्यते सूर्यो मरीचिमादत्ते सर्वस्मात् भुवनादधे तस्याः पाकविशेषेण स्मृतं कालविशेषणम् न देवप्रभवात् काचित् अक्षय्यास्यन्तदे यथा तानद्योऽभिसमायन्ते सोरुः सतेन निवर्तते एवन्नानासमुत्थानाः काला संवत्सरग्रश्रिताः अनुषश्च महषश्च सर्वे समवयन्त्रितम् सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरम् विद्यात् तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढः प्रदृश्यते संवत्सरप्रत्यक्षेण नाधिसत्त्वः प्रदृश्यते पटरो विक्लिधः पिङ्गः एतद्वरुणलक्षणम् यत्रैतदुपदृश्यते सहस्रम् तत्र नीयते एकगुंहि शिरो नानामुखे कृत्स्नम् तदृतुलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितम् त्वेव दृह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रम् ते अन्यद्यदतम् ते अन्यत् विश्वरूपे अहनीद्यौरिवासे विश्वाहि मायावसि स्वधावः भद्राते पूषन्निहरातिरस्विते नात्र भुवनम् न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमम् विद्यात् एतद्वै संवत्सरस्य प्रियतमगुम् रूपम् योऽस्य महानर्त उत्पश्यमानो भवति इदम् पुण्यम् कुरुष्वेति तमाहरणम् दद्यात्
साकञ्जानागुं सप्ततमाहुरेकजं षडुद्यमारुषयो देवजा इति तेषामिष्टानि विहितानि धामशः स्तात्रेरेजन्ते विकृतानि रूपशः को नु मर्या अमिथितः सखा सखायमब्रवीत् जहाको अस्मदीशते यस्तित्याज सखि विदगुं सखायम् न तस्य वाच्य विभागो अस्ति यदि गुं शृणोत्यलक गुं शृणोति न हि प्रवेद सुकृतस्य पन्थामिति ऋतुरऋतुना रुद्यमानः विननाथाभिधावः शश्रिशत्रिगुंशकावल्गाः शुक्लकृष्णौ च शाष्टिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमः स्मृतः अमोनातयतेत्यन्यान् अमोगुश्च परिरक्षतः एतावाच प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणम् कालपर्यये विशेषणम् तु वक्ष्यामः ऋतूनाम् तन्निबोधता शुक्लवासा रुद्रगणः ग्रीष्मेणा वर्तते सः निजहम् पृथिवेगुम् सर्वाम् ज्योतिषा प्रतिख्येन सह विश्वरूपाणि वासागुंसे आदित्यानाम् निबोधता संवत्सरेणम् कर्मफलम् वर्षाभिर्ददतागुंसः अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेनाव्यथयन्निव रुरुदक्ष इव दृश्यते लालयते ज्वलतश्चैव शाम्यतश्चास्य चक्षुषे या वै प्रजा प्रगृह्यन्ते संवत्सराता प्रगृह्यन्ते या प्रतितिष्ठन्ते संवत्सरेता प्रतितिष्ठन्ते वर्षाभ्य इत्यर्थः अक्षिदुःखोथितस्यैव विप्रसन्ने कनीनिके आङ्गे चाद्गणम् नास्ति रुहूणाम् तन्निबोधता कनकाभानि वासागुंसे अहतानि निबोधता अन्नमश्नीतमृज्मीता अहम् वो जीवनप्रदः एतावाच प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिदोन्वन्तो भिघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषु मुखमिव सन्नद्धा सह ददृशेः अपध्वस्तैर्वस्ति वर्णैरिव विशिखासः कपर्दिनः अक्रुधस्य योच्यमानस्य क्रुद्धस्येव लोहिनी हेमतश्चक्षुषे विद्यात् अक्ष्णयो क्षिपणोरिव दुर्भिक्षम् देवलोकेषु मनो नामुदकम् गृहे एतावाच प्रवदन्ति वैद्युतो यान्ति शैशिरेः ता अग्निः पवमाना अन्वैक्षता इह जीविकामपरिपश्यन् तस्यैषा भवति इहेहवस्व तपसः मरुतः सूर्यत्वचः
शर्म सप्रथा आवृणे अतिताम्राणि वासागुंसे अष्टिवज्रिशतग्नि च विश्वे देवा विप्रहरन्ते अग्निजिह्वा असश्चता नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृकश्चन विद्यते दिव्यस्यैका धनुरार्णिः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्जामचिनत् स्वयं तदिन्द्रधनुरित्यज्यम् अब्रवर्णेषु चक्षते एतदेव शय्योर्बार्हस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरार्त्रिः शिर उत्पिपेशा सप्रवर्ग्यो भवत् तस्माद्यः सप्रवर्गेण यज्ञेन यजते रुद्रस्य शशिर प्रतिदधाति नैनगुं रुद्र आरुको भवति य एवं वेद अर्त्योर्ध्वाक्षोतिरश्चात् शिशिर प्रदृश्यते नैव रूपं न वा सागुंसे न चक्षु प्रतिदृश्यते अन्योन्यन्तु न हि गुश्रातः सतस्तद्देव लक्षणम् लोहितोऽक्ष्निशारशीर्ष्णिः सूर्यस्योदयनम् प्रति त्वम् करोषिण्यञ्जलिकाम् त्वम् करोषि निजानुकाम् निजानुकामेऽन्यञ्जलिकाम् अमीवाचमुपासतामिते तस्मै सर्वऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधाम् ब्राह्मण आप्नोति य एवं वेदा स खलु संवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामानभिवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुंशुमते मतिष्ठत् या न कृष्णो दशभिः सहस्रैः आवर्तमिन्द्रश्च चाधमन्तम् उपस्नुहितम् नृपनामथद्राभिते एतयैवेन्द्रः सला वृक्ष्यासः असुरान् परिवृश्यते पृथिव्यगुंशुमते तामन्ववस्थितः संवत्सरो दिवम् च नैवम् विदुषाचार्यान्ते वासिनौ अन्योन्यस्मै द्रुह्याता यो द्रुह्यते भ्रश्यते स्वर्गाल्लोकात् इत्युतुमण्डलानि सूर्यमण्डलान्याख्यायिका अथ ऊर्ध्वपुंस निर्वचनाः भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनोभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महिम् महेशाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु
समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः पंकज नयना पन्ना
पङ्कजनयन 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 Some
शुभ सदा शिव साई शंकर शंभो महादेवा सांब सदा शिव साई शंकर शंभो महादेवा ईश्वर शंभो शिव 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 शंभो सत्य साई ईश्वर शंभो शिव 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 शंभो सत्य साई ईश्वर शंभो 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 महादेवा शिव शंभो महादेवा शिव साई शंकर शंभो महादेवा सांब सदा शिव साई शंकर शंभो महादेवा हर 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 शंभो सत्य साईश्वर शंभो शिव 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 शंभो सत्य साईश्वर शंभो शिव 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 शंभो सत्य साईश्वर शंभो शिव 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 शंभो ईश्वर शंभो शंभो महादेवा शिव शंभो महादेवा श्री रामचंद्र जय रामचंद्र रामचंद्र जय रामचंद्र रामचंद्र जय रामचंद्र दशरथ नंदन दयाभिराम दशरथ नंदन दयाभिराम दशरथ नंदन
दयाभिराम साई देवा सत्य साई देवा सत्य साई देवा सत्य साई देवा लाए शु बुद्ध नानक लाए शु बुद्ध नानक लाए शु बुद्ध नानक बुद्धर नानक स्वराष्ट्र महावीर तुम हो स्वराष्ट्र महावीर तुम हो स्वराष्ट्र महावीर तुम हो स्वराष्ट्र महावीर तुम हो राम भी तुम हो कृष्ण भी तुम हो तुम हो कृष्ण भी तुम हो राम भी तुम हो कृष्ण भी तुम हो तुम हो कृष्ण भी तुम हो विश्वरूप
रूप तुम हो, साई विश्व रूप तुम हो, साई विश्व रूप तुम हो, सर्वधर्म प्रिय देवा परमेश्वरी अखिलांडेश्वरी परमेश्वरी अखिलांडेश्वरी आदि पराशक्ति पालय मा आदि पराशक्ति पालय मा आदि पराशक्ति पालय मा आदि पराशक्ति पालय मा श्री भुवनेश्वरी राज राजेश्वरी भुवनेश्वरी राज राजेश्वरी भुवनेश्वरी राज राजेश्वरी भुवनेश्वरी राज राजेश्वरी आनंद रूपिणी पालय मा आनंद रूपिणी पालय मा सदानंद रूपिणी पालय मा सदानंद रूपिणी पालय मा परमेश्वरी अखिलांडेश्वरी परमेश्वरी अखिलांडेश्वरी आदि पराशक्ति पालय मा आदि पराशक्ति पालय मा श्री भुवनेश्वरी राज राजेश्वरी भुवनेश्वरी राज राजेश्वरी आनंद रूपिणी पालय मा आनंद रूपिणी पालय मा सदानंद रूपिणी पालय मा अम्ब परमेश्वरी अखिलांडेश्वरी जनार्दना नंदलाला गोविंदा गोपाला जनार्दना नंदलाला गोविंदा कृष्णा हरे कृष्णा हरे कृष्णा
గోవింద గోపాల జనార్దన నందలాల గోవింద గోపాల పవన సీతారా సాయి రామ భజ మన హరే హరే భజ మన హరే హరే సాయి రామ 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 భజ మన హరే హరే రామ రామ భజ మన హరే హరే రామ భజ మన హరే హరే సాయి రామ భజ మన హరే హరే సాయి రామ భజ మన హరే హరే రామ రామ భజ మన హరే హరే రామ రామ భజ మన హరే హరే రఘుపతి రాజా రామ రఘుపతి రాజా పతిత పవన సీతారా పతిత పవన సీతారా సాయి రామ భజ మన హరే హరే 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 రామ భజ మన హరే హరే వనమాలి వాసుదేవా జగన్మోహన రాధారమణా వనమాలి వాసుదేవా జగన్మోహన రాధారమణా వనమాలి వాసుదేవా జగన్మోహన రాధారమణా వనమాలి వాసుదేవా జగన్మోహన రాధారమణా జగన్మోహన రాధారమణా జగన్మోహన రాధారమణా జగన్మోహన రాధారమణా జగన్మోహన రాధారమణా శివదన సరసి జనయన జగన్మోహన రాధారమణా శివదన సరసి జనయన జగన్మోహన రాధారమణా
మాలి వాసుదేవా జగన్మోహన రాధారమణ మాలి వాసుదేవా జగన్మోహన రాధారమణ జగన్మోహన రాధారమణ జగన్మోహన రాధారమణ జగన్మోహన రాధారమణ జగన్మోహన రాధారమణ శశివదన సరసి జనయన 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 జగన్మోహన రాధారమణ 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 హరి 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 రాధారమణ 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 జగన్మోహన రాధారమణ ఓం జయ జగదీశ హరి స్వామి సత్య సాయి హరి భక్త జనా సంరక్షక భక్త జనా సంరక్షక భక్తి మహేశ్వర ఓం జయ జగదీశ హరి శివదనా శ్రీకర సర్వా ప్రాణపతి స్వామి సర్వా ప్రాణపతి ఆశ్రిత కల్పలతీకా ఆశ్రిత కల్పలతీకా ఆపర బాంధవ ఓం జయ జగదీశ హరి మాత పితా గురు దైవము మరి అంతయు నీవే స్వామి మరి అంతయు నీవే నార బ్రహ్మ జగన్నాథ నార బ్రహ్మ జగన్నాథ నాగేంద్ర శయన ఓం జయ జగదీశ హరి ఓంకార రూప ఓజస్వి ఓ సాయి మహాదేవ సత్య సాయి మహాదేవ మంగళారతి అందుకో మంగళారతి అందుకో మంగళగిరి హరి ఓం జయ జగదీశ హరి నారాయణ నారాయణ ఓం సత్యనారాయణ నారాయణ నారాయణ ఓం నారాయణ నారాయణ ఓం సత్యనారాయణ నారాయణ ఓం సత్యనారాయణ నారాయణ ఓం ఓం జయ సద్గురుదేవా నారాయణ నారాయణ ఓం సత్యనారాయణ నారాయణ నారాయణ ఓం నారాయణ నారాయణ ఓం సత్యనారాయణ నారాయణ ఓం సత్యనారాయణ నారాయణ ఓం ఓం జయ సద్గురుదేవా నారాయణ నారాయణ ఓం సత్యనారాయణ నారాయణ నారాయణ ఓం నారాయణ నారాయణ ఓం సత్యనారాయణ నారాయణ ఓం సత్యనారాయణ నారాయణ ఓం సమస్తలోకా సుఖినో భవంతు శాంతి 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 జై బోలో భగవాన్
श्री सत्य साई बाबा जी की जय। ओम साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्व प्रचोदयात्। ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्व प्रचोदयात्। ॐ